युक्तामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णबिम्बाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं च विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यव्यपणेन्द्रः नजविघ्नमयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्याधरार्थी लभतेधरं पुत्रार्थी लभते पुत्रात् मोक्षार्थी मोक्षमाप्नुयात् गणपतिस्तोत्रं षण्मासात् सफलं भवेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरजवक्त्राद्य पारिषद्या परशतं विघ्नं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्रायं शक्ते पौत्रमरध्वजं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने तथैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्माणशेषेण पावनानि ततः युधिष्ठिरश्चान्तरमं पुनरेवाभ्यवाचः युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्दकं नमक्कन्तः प्राप्नुयुर्मानवाशुमं गोधर्मः सर्वधर्माणां भवतः परमो महः इन्द्रमन्मुच्यते जन्मो जन्मसंसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवन्नामसहस्रेण पुरुषः सर्वोत्तिरः त्वमेव राजयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवन्नमस्यं च यजमानस्तमेव च अनादिनं विष्णुं सर्वलोकमहेश्वरं योगाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगमो मनः यद्भक्त्या पुण्डरीकाक्षं स्वैरक्षेणः सदा परमं यो महद्वेगः परमं यो महत्तमः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्यक्तिः यतः सर्वाणि भूतानि भवन्त्यादिवागमे यस्मिन् चक्रयं गान्धि पुनरेवैरक्षयेत् तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिविपर्येतानि तानि पक्षानि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नक्षत्रधा देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्तिं देवकीनन्दनः सुधावासुदयं तस्य शान्तग्देवनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनच्युतः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां शुद्धवो भानुतिरीकं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देवैकर्मो मन्त्रः शङ्खपन्नन्दकीलक्ष्मीकीलकम् रामधर्मागदाधरैकस्त्रम् गदाङ्गवाणि रक्षोभ्यैः नेत्रम् सामेति कवचम् आनन्दं परब्रह्मेति योनिः विदुरसुदर्शनकालैः बन्धः श्रीविश्वरूपैः ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामयोगः ध्यानम् श्रीयोगन्द्रप्रदेशे सुजिमणिविलसत्सैकते मौक्तिकानां मालावृत्तासनस्तस्फटिकमणिभिर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुण्डलीयूषवक्षैः आनन्दीन पुनीयाधरिणविरतः
शङ्खपाणिर्मुकुन्दः भूपालौ यस्य नाभिर्वीरसुरनिरश्चन्द्रसूर्योऽनेत्रे कर्णावाचा शिरोद्योन्मुखमविदधनो यस्य वास्तेयमपि अन्धस्तं यस्य विश्वं सुरनरगतभो भोविगन्धर्वदैत्यैः क्षिप्रं ब्रह्मं जगेदं त्रिभुवनोरुषं विष्णुमीशं नमामि शान्ताकारं पुरशयनं पद्मनाभं सुरेशं विश्वाकारं जगत्सदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगियुक्तानगम्यं वन्दे विष्णुं भवभयकरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासशान्तं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सगरीरकुण्डलं सहीरवस्त्रं सरसीरुवेक्षणं समारवक्षःसरसोऽभिकौस्तुभं नमामि विष्णुं शिरसादमुद्रं कायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुधश्याममायराक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां